स्वाहा। अवसत्त्वानग्निं वामहवः दिने तिष्ठ अस्य उषसि यष्ट अवयोखिने वरुणं राणीभिः मुडिकं सुहवान एधि स्वाहा। इदमग्निभ्रूणाभ्यम् ॐ आयासाग्निं सान्याभिषष्टि पाशसतोमित्वपयासिः आया नो जज्ञं वैहास्याया नो देहि विसर्गुं स्वाहा। इदमग्नये ॐ यतिशतं पूर्णं जसहस्रं जज्ञय पाशाविदतापहन्तं तेभिन्न अद्य सविता विष्णुं विश्वे मुञ्चन्तं मरुतः स्वर्गः स्वाहा। इदं भ्रूणाय सवित विष्णवे विश्वेभ्यो देवेभ्यो मर्केभ्यो सुखेभ्यः ॐ उदुतमं वरुणपाशमस्मं दधावधं मे मौजमुखासुधाय अवयानमदित्यप्रति तवनागयेषि आदित्यमेव ॐ उदुतमं वरुणपाशमस्मं दबाधवं विमध्यं मगुंसुधाय अथवायमदित्यप्रति तपनागसो आदित्य स्वाहा। इदं वरुणायः ॐ प्रजापतये स्वाहा। इदं प्रजापतये ॐ वैष्णवनामसुतवः ॐ वरदो मुढनामाग्ने नमः। मुढनामाग्ने आवाहयामि। मुढनामाग्ने अत्र गच्छ। मुढनामाग्ने इह गच्छ। मुढनामाग्ने इह तिष्ठ। अत्राधिष्ठानं कुरुमस्तु पूजा गृहाणां। मुढनामाग्ने आसनं नमः। मुढनामाग्ने पादासनं नमः। मुढनामाग्ने गन्धं नमः। मुढनामाग्ने पुष्पं भूषण। मुढनामाग्ने पुष्पाणि भूषण। मुढनामाग्ने गुदनैवेद्यं स्वाहा। ॐ प्राणाय स्वाहा। ॐ गोपालाय स्वाहा। ॐ व्यानाय स्वाहा। ॐ बुधानाय स्वाहा। ॐ समानाय स्वाहा। अमृतकृष्णमसि नमः स्वाहा। ଚମ୍ପେଇନି ରୋଡ଼ ଆସିଲାନି। ତ ମେଫେୟାର ପଠେଇଛନ୍ତି ନା? କେତେ ଦିନ ସେଠି ଚାଲିବ? 5 ଦିନ? 5 ଦିନ ମେଫେୟାର କେତେ ଦିନ ଚାଲିବ? ଆଜି ଲାଷ୍ଟ।